सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द नारायणाखिल गुरो भगवन्नमस्ते 96வது दशकम् भगवद् विभूति वर्णनम् முதல் श्लोकम् त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणामकारः तारो मन्त्रेषु राज्ञां मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्यनन्तः सुरसरिदपि च स्तोत्रसां विश्वमूर्ते இரண்டாவது श्लोकम् ब्रह्मज्ञानां बलिस्त्वं क्रतुषु च जप यज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे மூன்றாவது श्लोकम् धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिर्प्रियत्वात्मकमखिल पदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धम् நான்காவது श्लोकम् ज्ञानं कर्मापि भक्तिः तृतयमिह भवत् प्रापकं तत्र तावत् निर्विन्नानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगः त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसा भक्तियोगो ह्यमीषाम् ஐந்தாவது श्लोकम् ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाकगो नारको वा आविष्टं मां तु दैवात् भवजलनिधि पोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनु गुणवातायितस्तारयेथाः आरावद् श्लोकम् अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेतीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगेऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यः त्वरितमयि भगवत् प्रापको वर्धता मे ఏడవది श्लोकम् ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यः
तस्य मुक्तिकराग्रे त्वद्ध्यानेऽपीह तुल्या पुनः असुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपाचारुताभ्याम्. एटावद् श्लोकम्. निर्विण्णकर्म मार्गे खलु विषमतमे त्वत्कथादौ च गाढम् जातश्रद्धोऽपि कामान् अयि भुवनपते नैव शक्नोमि हातुम् तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्धया भजन्स्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंशु नङ्क्ष्यन्ति संगाः. 9வது श्लोकम्. कश्चित् क्लेशार्जितार्थ क्षय विमलमतिः नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहावा चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारीः उक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम्. 10வது श्लोकम्. ऐलप्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचर तद्वदुद्धूय सङ्गम् भक्तो तं संक्रियामां पवनपुरपते हन्त मे रुन्धिरोगान्. ओम सर्वत्र गोविन्दनाम संकीर्तनम्. गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते.